विमर्शनिरूपणाभिज्ञा प्रसूदुः सर्वदा प्रसूमणि सर्वभक्तिनिवारणे अग्रगण्याजिज्ञरूपा कलिकल्मसनाशनी कात्यायनी कालहन्त्री कमलाक्षिणनेशिता ताम्बूलपूरितामुखी दानमी कुसुमप्रिया मृगाक्षी मोहनी मुख्या मृडानी मित्ररूपिणी नित्यगुप्ता भक्तिनिर्धनयन्त्री निखिलेश्वरी भद्रादिवासनालाभ्या महापालय साक्षिणी प्राणिष्ठा प्रज्ञागणरूपिणी मातृबाणालसनिलया मत्तमात्राकरणरूपिणी महाकैलासनिलया मृडानी मृदुलोर्लता महानीया भयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्यागामसेविता श्रीषोडाक्षाक्षरी विद्या त्रिपुटागामकोटिका कटाङ्कीङ्करीभूता कमालकोटिसेविता तिरस्कृता चन्द्रप्रभा कालस्तेन्द्रप्रभा विक्रान्तरविप्रख्यातिकोणान्तरदीपिका दाक्षायिनी दत्यहन्त्री दक्षयज्ञविनाशने दुराकलोदिदाक्षी दहारसोज्ज्वलन्मुखी गुरुमित्तिर्गुणानिधिर्घोमाता गुहजन्मभुः देवेशी दण्डनीतिस्था दहाकारारूपिणी प्रतिमुख्यान्तराङ्कृति मण्डलपूजिता कलात्मिका कलानादा कार्यालोपनयोतिना सदा दामरावाणी सव्यदक्षिणसेविता आदिशक्तिरमययात्मा परमा पावनाकृतिः अनेकवति ब्रह्मजननी दिव्यविग्रह क्लीङ्कारी केवलागुत्या कैलस्यापधायिनी त्रिपुरा जगद्वन्दी त्रिमूर्तस्तदिष्टदागादा सिन्दूरातिलकाङ्किता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ज्ञानगम्या परिच्छेदा विग्रह सर्ववेदान्त संहेत्या सत्यानन्दस्वरूपिणी लोपमुद्रादिलायुक्ता ब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवच्यता योगिनी योगदा योगी योगानन्दयुगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रिया शक्तिस्वरूपिणी सर्वधारप्रतिष्ठा सुप्रतिष्ठा सदा सद्रूपधारिणी हस्तमोदजातैत्री लोकयात्राविधायिनी एकाग्नि भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदामसुता वृद्धा ब्रह्मैक्यस्वरूपिणी बृहति ब्रह्मणि ब्रह्मी ब्रह्मानन्दफलप्रिया दासरूपा बृहत्सेना भावभावाविवर्जिता आराध्या सुभकरी शोभना सुलभा कृतिः आदराजेश्वरी दायिनी राज्यवल्लभा राजकृपा राजपीठा निषेविता निजाश्रिता जलक्ष्मी आदा चतुरङ्गा प्रेश्वरी सागरमेखला दीप्तिसमनी सर्वलोकावशङ्करी सर्वथा त्रिसावित्री सच्चिदानन्दस्वरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बागुह्यरूपिणी सर्वपोति विनिर्मुक्ता सदा शिववति प्रदा साक्षी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मादावाहिनी धनम्बाह्य आराध्या कोमलाङ्गी गुरुप्रिया स्वातन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिस्वरूपिणी कनकाविषमाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपप्रियङ्करी नामपाराय अपेता नन्दिविद्यानटेश्वरी नित्या जगदाधिष्ठाना मुक्तिदा मुक्तिरूपिणी भवादानसुताकृष्टा कारान्यनदवानला दौर्भाग्यतूलवातूला जरद्बन्धारविप्रभा वाक्यातेन्द्रियावक्ता केगी भोगपर्वतधवैर्मुक्ति कालकुमारिका महेश्वरी महाकाली महाक्रात महाकला अपन्नचण्डिका चण्डा कुण्डासुरविशूदिनी चराक्षरात्मिका सर्वा लोकेशि विश्ववारिणी त्रिवक्षरा कुसुभगा गुणात्मिका स्वध्यापोर्णरूपा तदा पुष्पनिचारुकुले भोगवती सिद्धूवरा यज्ञरूपा प्रियप्रदा पुराराध्या परामर्शा पाटली कुसुमप्रिया महती मेरुनिलया कुन्दारकुसुमप्रिया वीराराध्या विराटरूपा गणजा विश्वतोमुखे तच्चकृपा प्राणा च प्राणराप्राणरूपिणी माताकभैरवाराध्या कुन्तनेन्यस्तराज्यपुः विभूतितेस्तेन निस्त्रैगुण्यपरापरा सत्याज्ञानां कोमलस्य परायणा भवत्नी कलामाला कामत्कामरूपिणी कलानिधि कला रसज्ञा रससेवभिः पुष्पपुरातना पूज्या पुष्करा पुष्करेक्षणा परं ज्योति परं धाम परमानुत्परात्परा पाकहस्ता मन्त्राभिषेकनी मूर्तामुख्य नित्यलुप्ता मृदिलामानसंसिका पतिप्रदा सत्यरूपा सर्वान्तर्यामिनी सति ब्रह्मणि ब्रह्मजननी बहुरूपा बृहत्पिता प्रसावित्री प्रचण्डाग्नि प्रतिष्ठापकरा कृतिः ईश्वरी प्राणदात्री पञ्चापति प्रीरूपिणी विशृङ्खला प्रीत्यात्ता वीरमाता विहितपशुः मुकुन्दा मुक्तनिलया मूलविग्रहरूपिणी भवाग्नि भवरोगाग्नि भवचक्रवर्तिनी छन्दसारा च प्रसारा मन्द्रसारा परोदरी उदारकी तिरुत्थामा वैभवावर्णरूपिणी अय्यने सर्वपणेषु भूत्वा ईराकलात्मिका। गम्भीरक्षणां दत्ता गर्भितागणलोलुपा कल्पनारहिता कान्ता कान्त कान्ता परिग्रह कार्यकारणां निरुक्ता काम तनत्कङ्कणताताङ्गा लीला विग्रहतारिणे अजान्तीं विरुमुक्ता मुग्धाक्षप्रसादने अन्तर्मुखा समाराध्या बहिर्मुखा सुदुर्लभा त्रयी त्रिवर्गनिलया निरामया निरालम्भा रामसुधा कृतिः संसारपङ्क निर्मग्ना समुद्धरणमण्डिता यज्ञप्रिया यज्ञ स्वरूपिणे धर्मदाराधनाध्यक्षा धनधान्य विवर्तने विप्रप्रिया विप्ररूपा विष्टब्रह्मकारिणे विष्टग्राह विद्रुमाभा वैष्णवी विश्वरूपिणे अनियोन्योर्निलया कूटस्थाकुलरूपिणे वीरगोस्तु प्रिया वीरा वैष्कर्यामनादरूपिणे कल्या विदग्धा भैरवासना तत्तादिकामत्वमये तत्तमद्धस्वरूपिणे कामजानप्रिया सौम्या सदा समकुटुम्बिणे सवामुसव्यभागस्या सर्वासुकृतारिणे स्वस्ता समराधुरा वेदा धीरसमर्चिता चैतन्याद्यसमाराध्य चैतन्य तदोदेहाकुष्टा करुणाधित्यपातला दक्षिणादिदक्षिणाराध्य प्रसन्नेरमुखाम्भुजा कौरणे केवलानद्य कैवल्याप्रदायिनी स्वप्रिया स्तुतिमते स्तुति संस्कृतवैभवा मनस्वने मानवते महेशी मङ्गलाकृतिः विश्वमात्रे जगत्रात्रे विशालाक्षी विरागिणी प्रकल्पावरमोदारा परमोदा मनोमये व्योमकेशी वैष्णवी पंचमे पंचभूतेश पंचसप्तमजानने शाश्वते शाश्वतैश्वर्य सर्वदाशम्भुमोहिने धराधराधन्य धर्मने धर्मवज्जिता लोकातीता गुणातीता सर्वातीता शमात्मिका बन्धुककुसुमा प्रख्या बाललीला विनोदिनी सुमङ्गले सुखगरे सुवेशाध्यात्मासने शिवान्यारिच्यता पीता शोभना शुद्धमानसा बिन्दुनात्मन सन्तस्ता पूर्वजातृभ्रान्तिका दशमुखासमाराध्य कुमराग्निवशङ्करे ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञानेश्वरूपिणे ज्ञानविमुक्ताभिभुवनाभात्रियोधगा अनयाभ्यवधारित्या वाञ्छितार्थप्रदायिने आभ्यादातिशया ज्ञाता सदारूपिणे अव्याकरणामूर्तिरज्ञा सद्भातिदीपिका अलगोपविदिता श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्री सुमशक्तैकस्वरूपे श्री ललिताम्बिका एवं श्री ललितादेव्यानाम्यां सहस्रकं इति ब्रह्माण्डपुराणे उत्तरखण्डे श्री हयग्रीव संवादे श्री ललितासहस्रनामस्तोत्रं समाप्तो।